अद्भुतं जीवनं स्तोत्रम् तवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमाना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राचा मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी मामाग्नेय्यां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नृत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गते वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिगभागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेवौष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूलिहृदयं मम पञ्चवक्त्रस्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपते कटद्वयं गिरिशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भायां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितम् सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठेत् शृणुयान् नित्यं श्रावयेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमसौ जयति सर्वदा अणिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देवयुद्धमध्ये ते सर्वदा
प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् तवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमाना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राचा मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी मामाग्नेय्यां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदागते वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिगभागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेवोष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूलिहृदयं मम पञ्चवक्त्रस्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपते कटद्वयं गिरिशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भायां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितम् सहस्रावर्तनं चास्य पुरश्चरणमीलितम् यः पठेत् शृणुयान् नित्यं श्रावयेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन
कालमृत्युमपि प्राप्तमसो जयति सर्वदा अनिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देवयुद्धमध्ये सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् भवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरम् मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभम् महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमाना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेवः प्राचा मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी मामाग्नेय्यां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैरृत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनायकः सर्वदा गति वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिगभागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेवोष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूलिहृदयं मम पञ्चवक्त्रस्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपते कटद्वयं गिरिशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भायां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभम् मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितम्
सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठेत् शृणुयान् नित्यं श्रावयेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वामृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमसो जयति सर्वदा अणिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देवयुद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् इति वसिष्ठकृतमृतसञ्जीवनकवचस्तोत्रम्